दक्षिणामूर्तये देहं प्राणपतेन्द्रियाण्यभिचलामुपदिञ्च सौम्यं विदुः श्रीबालान्तजलोपमास्त्वहमिति भ्रान्ताभृतंवादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये राहुग्रस्तविभागरेन्द्रसदृशो मायासाच्छादनात् सन्मात्रः करुणोपसंहरणतो यो भूत्सुसुप्तः पुमान् रागस्वाम् समिति प्रबोधसमये प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये पाल्या विश्वविदाग्रराजसकदा सर्वास्वस्थास्वपि व्यावृत्तास्मनोर्तमानमहान्यस्फुरन्तम् सदा स्वात्मानम् प्रकटीकरोति भजदान्यो भद्रजा भद्रजा तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये विश्वम् पश्यति कार्यकारणतया स्वस्वामिसम्बन्धितः शिष्याचार्यतया तदैव पितुरुद्राध्यात्मना भेदतः पुरुषोऽयम् राजापदर्थामिनः तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये मौनम् व्याख्या प्रकटितपरब्रह्मतत्त्वयुवानम् परसिद्धान्ते मधुदृशिगणैरावृतम् ब्रह्मनिष्ठैः आचार्येन्द्रम् गदगलितजन्मप्रमानन्दमूर्तिम् स्वात्मारामम् मुदितवदनम् श्रीदक्षिणामूर्तिमीडे किं वर्णयामतमरूपमचिन्त्यमेतत् किं चादिशेयमसुरक्षितकानि भूरि किं चाहमेषु दुरितानि तवाद्भुतानि सुरेषु देव्यसुरदेवगणाधिकेषु दुर्गे स्मृताहरसि देविमशेषु जन्तोः स्वस्ते स्मृतामनिमदेव शुभान् ददाति दारिद्र्यदुःखमनहारि नात्मन्या सर्वोपकाराय सदाग्रहिता शरणागतदीनार्थमरिष्टा नमदाजने सर्वस्यार्तिहरे देवि नाराय नमोऽस्तुते महाकाली महालक्ष्मी महादर्शनेन्द्र स्वरूपिणी वाराहीदेवी नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि అందరూ ఎక్కడి వాళ్ళు అక్కడ ఒకసారి కూర్చోండి శివగణజవరిష్టం సకల కళ్యాణమూర్తిం పరశుమభజహస్తం శోభితం మోదకేన అరుణకుసుమమాలా